श्रीगणेशाय नमः। घृणिसूर्याय नमः। सूर्यस्तुतिः। श्रीभैरवी उवाच भगवन् देवदेवेश भक्तानुग्रहकारक देहास्वास्थ्यं परं दुःखं भवेदिति न संशयः। रोगैर्जीर्णो यदा देहस्तदा कं दैवतं श्रयेत्। यं स्तुत्वा स्वास्थ्यमाप्नोति तदुपासनमादिश। श्रीभैरव उवाच शृणु देवी प्रवक्ष्यामि लोकानुग्रहकाम्यया। रोगाजगरग्रस्तानां जन्तूनां पापचेतसां स्मरणं धारणं चैव सूर्यस्यार्चनमेव च। ज्वरातिसाररोगाणां नाशनं स्मरणादपि। कुष्ठविचर्चिकादद्रो सन्निपातादिनाशनम्। सूक्ष्मातिसूक्ष्मं यत्तेजो तं देवं शरणं श्रये। वारयेद्विघ्नराशिंश्च तमांसि च मुहुर्मुहुः। अन्तर्वातौधध्वंसीयस्तं देवं शरणं श्रये। आकाशरूपो विश्वात्मा देवः प्रकटितः प्रभो। द्योतनात्रिषु लोकेषु तं दैवं शरणं श्रये। ध्यायनात् सर्वलोकेषु चिन्तनादपराजितम्। बुद्ध्यात् सर्वसमायुक्तं तं देवं शरणं श्रये। धीप्रेरकं तु यत्तेज सर्वपापकमव्ययम्। बुद्धे पारङ्गतं यत्तत् शरण्यं शरणं श्रये। यत्तदादिशते बुद्धिर्गर्भः सदसदात्मकम्। आर्तो भक्त्या च परमं शरणं तं व्रजाम्यहम्। रक्तपुष्पसमायुक्तं गृहीत्वोद्यन्तमर्चयेत्। प्रतिश्लोकमर्धपुष्पं दत्त्वा प्राञ्जलिकं स्थितम्। सर्वे रोगाः प्रणश्यन्ति लोताविस्फोटकादयः। भगन्धरशिरोरोग मूत्ररोगास्मरीयुताः। श्वेतकोष्ठाद्यदेशार पापयुकुक्षिसमुद्भवाः। त्वग्रोगा ये क्षुद्ररोगा ये त्वन्ये च महेश्वरी। ते सर्वे सम्प्रणश्यन्ति स्तोत्रस्यानुकीर्तनात्। आपन्न आपदो मुच्येत् बद्धो मुच्येत बन्धनात्। अपुत्रः पुत्रमाप्नोति कन्या विन्दति सत्पतिम्। भीतो भयात् प्रमुच्येत चेत्याज्ञा पारमेश्वरी। इदं रहस्यं परमं नाख्येयं यस्य कस्यचित्। गुह्यं गुह्यतमं लोके वेदतन्त्रसमुत्थितम्। सर्वतः सारमुद्धृत्य वस्नेहात् प्रकाशितम्। नातः परतरं स्तोत्रं सूर्यस्याराधनं परम्। अत्र पूज्यो रविर्देवी स्तोत्रेणानेन भक्तितः। सायं प्रातर्नमस्कृत्य नान्यमद्याज्जलं पिबेत्। वर्षेणैव भवेत् सिद्धि
ऋति सत्यं वरानने बद्धपद्मासनो देवः प्रसन्नो भक्तवत्सलः सप्ताश्वः सप्तजिह्वश्च द्विभुजः पातु नो रविः अकृतानि च पुष्पाणि सलिलारुणचन्दनैः अर्घ्यं दत्त्वा प्रयत्नेन सूर्यनामानि कीर्तयेत् नमस्ते विश्वरूपाय नमस्ते ब्रह्मरूपिणे सहस्ररश्मये नित्यं नमस्ते सर्वतेजसे नमस्ते रुद्रवपुषे नमस्ते भक्तवत्सल पद्मनाम नमस्तेस्तु कुण्डलाङ्गदशोभित नमस्ते सर्वलोकेश जगत्सर्वं प्रबोधसे सुकृतं दुष्कृतं चैव सर्वं पश्यसि सर्वगा सत्यदेव नमस्तेस्तु प्रसीद मम भास्कर दिवाकर नमस्तेस्तु प्रभाकर नमोऽस्तु ते आश्रमस्थस्ततः पूजा प्रतिमां चापि पूजयेत् उदयस्तु महाभानुस्तेजसा चाभयङ्करा सहस्ररश्मिदीप्तिश्च ह्यादित्यः प्रीयतां मम श्रीभैरवी उवाच भगवन् देवदेवेश भक्तानुग्रहकारक देहास्वास्थ्यं परं दुःखं भवेदिति न संशयः रोगैर्जीर्णो यदा देहस्तदा कं दैवतं श्रयेत् यं स्तुत्वा स्वास्थ्यमाप्नोति तदुपासनमादिश श्रीभैरव उवाच शृणु देवी प्रवक्ष्यामि लोकानुग्रहकाम्यया रोगाजगरग्रस्तानां जन्तूनां पापचेतसां स्मरणं धारणं चैव सूर्यस्यार्चनमेव च ज्वरातिसाररोगाणां नाशनं स्मरणादपि कुष्ठविचर्चिकादद्रो सन्निपातादिनाशनम् सूक्ष्मातिसूक्ष्मं यत्तेजो तं देवं शरणं श्रये वारयेद्विघ्नराशिंश्च तमांसि च मुहुर्मुहुः अन्तर्वातौधध्वंसीयस्तं देवं शरणं श्रये आकाशरूपो विश्वात्मा देवः प्रकटितः प्रभो द्योतनात्रिषु लोकेषु तं दैवं शरणं श्रये ध्यायनात् सर्वलोकेषु चिन्तनादपराजितम् बुद्ध्यात् सर्वसमायुक्तं तं देवं शरणं श्रये धीप्रेरकं तु यत्तेज सर्वपापकमव्ययम् बुद्धे पारङ्गतं यत्तत् शरण्यं शरणं श्रये यत्तदादिशते बुद्धिर्गर्भः सदसदात्मकम् आर्तो भक्त्या च परमं शरणं तं व्रजाम्यहम् रक्तपुष्पसमायुक्तं गृहीत्वोद्यन्तमर्चयेत् प्रतिश्लोकमर्धपुष्पं दत्त्वा प्राञ्जलिकं स्थितम् सर्वे रोगाः प्रणश्यन्ति लोता विस्फोटकादयः
भगन्धरशिरोरोग मूत्ररोगास्मरीयुताः श्वेतकोष्ठाद्यदेशार पापयुकुक्षिशमुद्भवाः त्वग्रोगा ये क्षुद्ररोगा ये त्वन्ये च महेश्वरी ते सर्वे सम्प्रणश्यन्ति स्तोत्रस्यानुकीर्तनात् आपन्न आपदो मुच्येत् बद्धो मुच्येत बन्धनात् अपुत्रः पुत्रमाप्नोति कन्या विन्दति सत्पतिम् भीतो भयात् प्रमुच्येत चेत्याज्ञा पारमेश्वरी इदं रहस्यं परमं नाख्येयं यस्य कस्यचित् गुह्यं गुह्यतमं लोके वेदतन्त्रसमुत्थितम् सर्वतः सारमुद्धृत्य वह्नेहात् प्रकाशितम् नातः परतरं स्तोत्रम् सूर्यस्याराधनं परम् अत्र पूज्यो रविर्देवी स्तोत्रेणानेन भक्तितः सायं प्रातर्नमस्कृत्य नान्यमद्याज्जलं पिबेत् वर्षेणैव भवेत् सिद्धिरिति सत्यं वरानने बद्धपद्मासनो देवः प्रसन्नो भक्तवत्सलः सप्ताश्वः सप्तजिह्वश्च द्विभुजः पातु नो रविः अकृतानि च पुष्पाणि सलिलारुणचन्दनैः अर्घ्यं दत्त्वा प्रयत्नेन सूर्यनामानि कीर्तयेत् नमस्ते विश्वरूपाय नमस्ते ब्रह्मरूपिणे सहस्ररश्मये नित्यं नमस्ते सर्वतेजसे नमस्ते रुद्रवपुषे नमस्ते भक्तवत्सल पद्मनाम नमस्तेस्तु कुण्डलाङ्गदशोभिता नमस्ते सर्वलोकेश जगत्सर्वं प्रबोधसे सुकृतं दुष्कृतं चैव सर्वं पश्यसि सर्वगा सत्यदेव नमस्तेस्तु प्रसीद मम भास्कर दिवाकर नमस्तेस्तु प्रभाकर नमोऽस्तु ते आश्रमस्थस्ततः पूजा प्रतिमां चापि पूजयेत् उदयस्तु महाभानुस्तेजसा चाभयङ्करा सहस्ररश्मिदीप्तिश्च ह्यादित्यः प्रीयतां मम श्रीभैरवी उवाच भगवन् देवदेवेश भक्तानुग्रहकारक देहास्वास्थ्यं परं दुःखं भवेदिति न संशयः रोगैर्जीर्णो यदा देहस्तदा कं दैवतं श्रयेत् यं स्तुत्वा स्वास्थ्यमाप्नोति तदुपासनमादिश श्रीभैरव उवाच शृणु देवी प्रवक्ष्यामि लोकानुग्रहकाम्यया रोगाजगरग्रस्तानां जन्तूनां पापचेतसां स्मरणं धारणं चैव सूर्यस्यार्चनमेव च ज्वरातिसाररोगाणां नाशनं स्मरणादपि कुष्ठविचर्चिकादद्रो सन्निपातादिनाशनम् सूक्ष्मातिसूक्ष्मं यत्तेजो तं देवं शरणं श्रये वारयेद्विघ्नराशिंश्च
तमांसि च मुहुर्मुहुः अन्तर्वातौ दध्वंसीयस्तं देवं शरणं श्रये आकाशरूपो विश्वात्मा देवः प्रकटितः प्रभो द्योतनात्रिषु लोकेषु तं दैवं शरणं श्रये ध्यायनात् सर्वलोकेषु चिन्तनादपराजितम् बुद्ध्यात् सर्वसमायुक्तम् तं देवं शरणं श्रये धीप्रेरकं तु यत्तेज सर्वपापकमव्ययम् बुद्धे पारङ्गतं यत्तत् शरण्यं शरणं श्रये यत्तदादिशते बुद्धिर्गर्भः सदसदात्मकम् आर्तो भक्त्या च परमं शरणं तं व्रजाम्यहम् रक्तपुष्पसमायुक्तं गृहीत्वोद्यन्तमर्चयेत् प्रतिश्लोकमर्धपुष्पं दत्त्वा प्राञ्जलिकं स्थितम् सर्वे रोगाः प्रणश्यन्ति लोता विस्फोटकादयः भगन्धरशिरोरोग मूत्ररोगास्मरीयुताः श्वेतकोष्ठाद्यदेशार पापयुकुक्षिसमुद्भवाः त्वग्रोगा ये क्षुद्ररोगा ये त्वन्ये च महेश्वरी ते सर्वे सम्प्रणश्यन्ति स्तोत्रस्यानुकीर्तनात् आपन्न आपदो मुच्येत् बद्धो मुच्येत बन्धनात् अपुत्रः पुत्रमाप्नोति कन्या विन्दति सत्पतिम् भीतो भयात् प्रमुच्येत चेत्याज्ञा पारमेश्वरी इदं रहस्यं परमं नाख्येयं यस्य कस्यचित् गुह्यं गुह्यतमं लोके वेदतन्त्रसमुत्थितम् सर्वतः सारमुद्धृत्य वस्नेहात् प्रकाशितम् नातः परतरं स्तोत्रम् सूर्यस्याराधनं परम् अत्र पूज्यो रविर्देवी स्तोत्रेणानेन भक्तितः सायं प्रातर्नमस्कृत्य नान्यमद्याज्जलं पिबेत् वर्षेणैव भवेत् सिद्धिरिति सत्यं वरानने बद्धपद्मासनो देवः प्रसन्नो भक्तवत्सलः सप्ताश्वः सप्तजिह्वश्च द्विभुजः पातु नो रविः अकृतानि च पुष्पाणि सलिलारुणचन्दनैः अर्घ्यं दत्त्वा प्रयत्नेन सूर्यनामानि कीर्तयेत् नमस्ते विश्वरूपाय नमस्ते ब्रह्मरूपिणे सहस्ररश्मये नित्यं नमस्ते सर्वतेजसे नमस्ते रुद्रवपुषे नमस्ते भक्तवत्सला पद्मनाम नमस्तेस्तु कुण्डलाङ्गदशोभिता नमस्ते सर्वलोकेश जगत्सर्वं प्रबोधसे सुकृतं दुष्कृतं चैव सर्वं पश्यसि सर्वगा सत्यदेव नमस्तेस्तु प्रसीद मम भास्कर दिवाकर नमस्तेस्तु प्रभाकर नमोऽस्तु ते आश्रमस्थस्ततः पूजा प्रतिमां चापि पूजयेत् उदयस्तु महाभानुस्तेजसा चाभयङ्करा स
सहस्ररश्मिदीप्तिश्च ह्यादित्यः प्रीयतां मम। श्रीभैरवी उवाच भगवन् देवदेवेश भक्तानुग्रहकारक देहास्वास्थ्यं परं दुःखं भवेदिति न संशयः। रोगैर्जीर्णो यदा देहस्तदा कं दैवतं श्रयेत् यं स्तुत्वा स्वास्थ्यमाप्नोति तदुपासनमादिश। श्रीभैरव उवाच शृणु देवी प्रवक्ष्यामि लोकानुग्रहकाम्यया रोगाजगरग्रस्तानां जन्तूनां पापचेतसां स्मरणं धारणं चैव सूर्यस्यार्चनमेव च ज्वरातिसाररोगाणां नाशनं स्मरणादपि कुष्ठविचर्चिकादद्रो सन्निपातादिनाशनम् सूक्ष्मातिसूक्ष्मं यत्तेजो तं देवं शरणं श्रये वारयेद्विघ्नराशिंश्च तमांसि च मुहुर्मुहुः अन्तर्वातौधध्वंसीयस्तं देवं शरणं श्रये आकाशरूपो विश्वात्मा देवः प्रकटितः प्रभो द्योतनात्रिषु लोकेषु तं दैवं शरणं श्रये ध्यायनात् सर्वलोकेषु चिन्तनादपराजितम् बुद्ध्यात् सर्वसमायुक्तं तं देवं शरणं श्रये धीप्रेरकं तु यत्तेज सर्वपापकमव्ययम् बुद्धे पारङ्गतं यत्तत् शरण्यं शरणं श्रये यत्तदादिशते बुद्धिर्गर्भः सदसदात्मकम् आर्तो भक्त्या च परमं शरणं तं व्रजाम्यहम् रक्तपुष्पसमायुक्तं गृहीत्वोद्यन्तमर्चयेत् प्रतिश्लोकमर्धपुष्पं दत्त्वा प्राञ्जलिकं स्थितम् सर्वे रोगाः प्रणश्यन्ति लोता विस्फोटकादयः भगन्धरशिरोरोग मूत्ररोगास्मरीयुताः श्वेतकोष्ठाद्यदेशार पापयुकुक्षिसमुद्भवाः त्वग्रोगा ये क्षुद्ररोगा ये त्वन्ये च महेश्वरी ते सर्वे सम्प्रणश्यन्ति स्तोत्रस्यानुकीर्तनात् आपन्न आपदो मुच्येत् बद्धो मुच्येत बन्धनात् अपुत्रः पुत्रमाप्नोति कन्या विन्दति सत्पतिम् भीतो भयात् प्रमुच्येत चेत्याज्ञा पारमेश्वरी इदं रहस्यं परमं नाख्येयं यस्य कस्यचित् गुह्यं गुह्यतमं लोके वेदतन्त्रसमुत्थितम् सर्वतः सारमुद्धृत्य वस्नेहात् प्रकाशितम् नातः परतरं स्तोत्रम् सूर्यस्याराधनं परम् अत्र पूज्यो रविर्देवी स्तोत्रेणानेन भक्तितः सायं प्रातर्नमस्कृत्य नान्यमद्याज्जलं पिबेत् वर्षेणैव भवेत् सिद्धि ऋति सत्यं वरानने
बद्धपद्मासनो देवः प्रसन्नो भक्तवत्सलः सप्ताश्वः सप्तजिह्वश्च द्विभुजः पातु नो रविः अकृतानि च पुष्पाणि सलिलारुणचन्दनैः अर्घ्यं दत्त्वा प्रयत्नेन सूर्यनामानि कीर्तयेत् नमस्ते विश्वरूपाय नमस्ते ब्रह्मरूपिणे सहस्ररश्मये नित्यं नमस्ते सर्वतेजसे नमस्ते रुद्रवपुषे नमस्ते भक्तवत्सला पद्मनाम नमस्तेस्तु कुण्डलाङ्गदशोभिता नमस्ते सर्वलोकेश जगत्सर्वं प्रबोधसे सुकृतं दुष्कृतं चैव सर्वं पश्यसि सर्वगा सत्यदेव नमस्तेस्तु प्रसीद मम भास्कर दिवाकर नमस्तेस्तु प्रभाकर नमोऽस्तु ते आश्रमस्थस्ततः पूजा प्रतिमां चापि पूजयेत् उदयस्तु महाभानुस्तेजसा चाभयङ्करा सहस्ररश्मिदीप्तिश्च ह्यादित्यः प्रीयतां मम श्रीभैरवी उवाच भगवन् देवदेवेश भक्तानुग्रहकारक देहास्वास्थ्यं परं दुःखं भवेदिति न संशयः रोगैर्जीर्णो यदा देहस्तदा कं दैवतं श्रयेत् यं स्तुत्वा स्वास्थ्यमाप्नोति तदुपासनमादिश श्रीभैरव उवाच शृणु देवी प्रवक्ष्यामि लोकानुग्रहकाम्यया रोगाजगरग्रस्तानां जन्तूनां पापचेतसां स्मरणं धारणं चैव सूर्यस्यार्चनमेव च ज्वरातिसाररोगाणां नाशनं स्मरणादपि कुष्ठविचर्चिकादद्रो सन्निपातादिनाशनम् सूक्ष्मातिसूक्ष्मं यत्तेजो तं देवं शरणं श्रये वारयेद्विघ्नराशिंश्च तमांसि च मुहुर्मुहुः अन्तर्वातौधध्वंसीयस्तं देवं शरणं श्रये आकाशरूपो विश्वात्मा देवः प्रकटितः प्रभो द्योतनात्रिषु लोकेषु तं दैवं शरणं श्रये ध्यायनात् सर्वलोकेषु चिन्तनादपराजितम् बुद्ध्यात् सर्वसमायुक्तं तं देवं शरणं श्रये धीप्रेरकं तु यत्तेज सर्वपापकमव्ययम् बुद्धे पारङ्गतं यत्तत् शरण्यं शरणं श्रये यत्तदादिशते बुद्धिर्गर्भः सदसदात्मकम् आर्तो भक्त्या च परमं शरणं तं व्रजाम्यहम् रक्तपुष्पसमायुक्तं गृहीत्वोद्यन्तमर्चयेत् प्रतिश्लोकमर्धपुष्पं दत्त्वा प्राञ्जलिकं स्थितम् सर्वे रोगाः प्रणश्यन्ति लोता विस्फोटकादयः भगन्धरशिरोरोग
मूत्ररोगास्मरीयुताः श्वेतकोष्ठाद्यदेशार पापयुकुक्षिशमुद्भवाः त्वग्रोगा ये क्षुद्ररोगा ये त्वन्ये च महेश्वरी ते सर्वे सम्प्रणश्यन्ति स्तोत्रस्यानुकीर्तनात् आपन्न आपदो मुच्येत् बद्धो मुच्येत बन्धनात् अपुत्रः पुत्रमाप्नोति कन्या विन्दति सत्पतिम् भीतो भयात् प्रमुच्येत चेत्याज्ञा पारमेश्वरी इदं रहस्यं परमं नाख्येयं यस्य कस्यचित् गुह्यं गुह्यतमं लोके वेदतन्त्रसमुत्थितम् सर्वतः सारमुद्धृत्य वह्नेहात् प्रकाशितम् नातः परतरं स्तोत्रम् सूर्यस्याराधनं परम् अत्र पूज्यो रविर्देवी स्तोत्रेणानेन भक्तितः सायं प्रातर्नमस्कृत्य नान्यमद्याज्जलं पिबेत् वर्षेणैव भवेत् सिद्धिरिति सत्यं वरानने बद्धपद्मासनो देवः प्रसन्नो भक्तवत्सलः सप्ताश्वः सप्तजिह्वश्च द्विभुजः पातु नो रविः अकृतानि च पुष्पाणि सलिलारुणचन्दनैः अर्घ्यं दत्त्वा प्रयत्नेन सूर्यनामानि कीर्तयेत् नमस्ते विश्वरूपाय नमस्ते ब्रह्मरूपिणे सहस्ररश्मये नित्यं नमस्ते सर्वतेजसे नमस्ते रुद्रवपुषे नमस्ते भक्तवत्सला पद्मनाम नमस्तेस्तु कुण्डलाङ्गदशोभिता नमस्ते सर्वलोकेश जगत्सर्वं प्रबोधसे सुकृतं दुष्कृतं चैव सर्वं पश्यसि सर्वगा सत्यदेव नमस्तेस्तु प्रसीद मम भास्कर दिवाकर नमस्तेस्तु प्रभाकर नमोऽस्तु ते आश्रमस्थस्ततः पूजा प्रतिमां चापि पूजयेत् उदयस्तु महाभानुस्तेजसा चाभयङ्करा सहस्ररश्मिदीप्तिश्च ह्यादित्यः प्रीयतां मम